युक्ताय मनश्चाय विषयानुपसेवते उत्क्रामन्तस्थितं वापि वञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैन पश्यन्तात्मानवस्थितं जग्नो प्राकृतात्मानो नय्यः पश्यन्ति चेतसः गामाविष्पजभूतानि धारयामहमो यसा उष्णामि चौषधि सर्वा सोममुत्पा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानस्तमायुक्ता पदमन्यं चतुर्विधं सर्वश्च चाहं हृदि सन्निविष्टो मतस्मति ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेद्यो मामेव वसङ्गोढो जानाति पुरुषोत्तमा स सर्वविभजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम्।